समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। आचमनीयं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। पुष्पाञ्जलि। गुरुर्ब्रह्मा गुरुर्विष्णु। Our guests will now साक्षात् परं ब्रह्मा तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। श्रीब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं विश्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। पुष्पाञ्जलिं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। संसारसमुद्रताय नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राज्यपूजनाभ्यां नमो नमः। श्रीगुरुपादुकाभ्यां कवित्ववाराशिसागराभ्यां दौर्भाग्यदावामुदमालिकाभ्यां दूरीकृतानं रविपद्धतेभ्यां नमो नमः। श्रीगुरुपादुकाभ्यां
her raw and fierce energy.